श्री गणेशाय नमः, श्री दत्तात्रेयाय नमः। अथ बोधरहस्यम्। संतप्तधन्यसन्यासिन् गुरुभक्तगतागतात् मुक्त्या आत्माप्तये तत्त्वजडचैतन्यविद्भवा स्वान्याज्ञं जडमन्याचिन्नामरूपात्मकं जडम् रोमत्वं मांसनाड्यस्थिभुवोद्भ्यो मूत्ररेतसी स्वेदोऽस्रलालेग्नेः क्षुत्रिन्निद्रातन्द्रारतिर्गतिः लौल्यं निरोधः प्रसाराकुञ्चने मरुतोऽथखात् कामक्रुड्लोभमोहाभिस्तदाढ्येयं जडातनुः वर्णाश्रमादिद्वन्द्वादिसम्बन्धादिपरो भवान् यन्निर्विकल्पं स्फुरति तदन्तःकरणं मनः तत्सङ्कल्पविकल्पाभ्यां तत्तु धीर्निश्चयात्मकम् अनुसन्धानकं चित्तमहङ्कारस्त्वहङ्कृतिः व्यानाधार्याद्यं श्रुतेस्तु शब्दभुग्वक्तिवाक्सखं समानाधारित्वचान्यत्स्पर्श्याश्यादातृदातृ च उदानाधाराधीर्नेत्राद्रूपभुक्सगमागमा जिह्वया प्राणवच्चित्तं रसभुग्रतिमूत्रकृत सापानाहङ्कृतिर्घ्राणाद्गन्धभुग्विड्विसर्गकृत कर्मज्ञानेन्द्रियैः पुण्यपापयोः सुखदुःखयोः भौक्तिके पञ्चके कर्तृभोक्तृत्वे द्वन्द्वतापि च तल्लिङ्गदेहतादात्म्यात् कर्तृत्वादिवृथार्जितम् हेतुदेहपरस्वात्मज्ञानान्मुक्तिर्ध्रुवाचिरात् स्वदिदृक्षरराज्ञानहेतुसाक्षीपरो भवान् निराकारस्वात्मबुद्धिमहाकारणसाक्ष्यपि स्थाणुरन्तर्बहिर्भास्वानात्मा रामो निराकृतिः चतुर्देहपरः साक्षी प्रत्यगीशोऽसि विद् अन्नासुहृद्यहङ्कारमयतादात्म्यतो भ्रमः स्थूलः पञ्चीकृतैर्भूतैः सूक्ष्मः कर्मेन्द्रियासुभिः धीन्द्रियैर्हेतुर्महांश्च तद्विदात्मन्यथोद्धृते अन्वयव्यतिरेकाभ्यां परं ब्रह्मैव शिष्यते भानं स्वप्नेस्योर्वभानेन्वयः प्राग्विस्मृतिः परः लिङ्गाभानेन्वयस्वापभानं प्राग्विस्मृतिः परः तद्विदोऽसु मनोध्याख्यागुणावस्थाभिदः पृथक् सुप्त्यभानेन्वयो भानं समाधौ प्राग्वदन्यकः त्यक्तत्रिदेहसङ्गस्य निष्कल्पस्य सुषुप्तिवत् स्थितिः परात्परं वस्तु सच्चिच्छर्म निराकृति क्ष्माप्कालैर्बीजलीनद्रुर्यथेक्ष्यो जागृतेस्तथा सुप्त्यवित्स्थजगद्देहौ तत्परत्वाविदः पुनः देहान्ते ज्ञस्याहन्तास्थविश्वाकारोऽनुजन्मदः अवस्था जागृतिस्वप्नो निद्रा तुर्या चतुष्टये विश्वतेजः प्राज्ञप्रत्यगभिमानिन ईरिताः दृक्कण्ठहृन्मूर्ध्नसंस्थाः स्थूलसूक्ष्ममुदुन्मुदः भोगारजस्सत्त्वतमः शुद्धसत्त्वगुणाः क्रमात् वाचोत्र वैखरी मध्या पश्यन्ती च परास्त्रिषु त्रिमात्रा ओङ्कृते स्त्वर्धा तुर्ये ज्ञात्वैवमादितः स्थूलः सूक्ष्मे कारणे तत्तन्महाकारणे क्रमात्
प्रविलाप्यानन्दमयस्वस्थो भवति नान्यथा। तस्माद्देहत्रये लीने धीलयस्स समाधिकः तत्ते परात्परं रूपं निर्विकल्पमवेहि सत्। घटादिवद्योर्जीवस्य विद्योपाधिस्तु तत्क्षये खस्थद्योवत्परात्मत्वं जीवत्वं लीयते चिरात्। ज्ञाते क्षराक्षराहन्ता परे तत्त्वे सतन्मयः सृष्टेः प्राङ् निर्विकल्पैकाचिद्ब्रह्मास्मीत्यभूत्विह। स्फूर्तिः खेवायुवत्साद्या मायाद्यस्तज्ञ ईश्वरः तत्र विश्वोद्गमेहाभूत् सान्या मायाथ तत्र तु जगत्स्यामिति सङ्कल्पो भून्महत्तत्त्वनामकः। विद्या विद्ये उभे माये तज्ज्ञौ सर्वेश जीवकौ जीवो विद्यावृतस्वाज्ञो महतोऽहङ्कृतिस्त्रिधा। क्रियाज्ञानद्रव्यशक्तिरजस्सत्त्वतमोगुणैः प्राणेन्द्रियान्तःकरणभूतान्यासङ्क्रमात्ततः ततो लोका विराट्तैश्चिदंशात् कार्यक्षमो भवत्। लोकाङ्गस्य रदास्तारा माया हास्यं निषादिने निमेषोन्मेषौ कटाक्षसृष्टिः कुक्षिरपाम्पतिः। नाड्यो नद्यो द्रुमाः केशा वृष्टिं रेतोऽस्थिपर्वतः। विराजस्थूलदेहोऽयं चराचरजगन्मयः दिग्वाय्वर्कप्रचेतोऽश्विवह्नीन्द्रोपेन्द्रमृत्युकाः। ज्ञानकर्मेन्द्रियाण्यन्तःकरणानि हरिष्यसि। ब्रह्मनारायणेशाश्च सूक्ष्मदेहोऽथ कारणम् अविद्याद्या महत्प्रत्यगीशो देहनिरासतः। तत्पदं व्यतिरेकात् त्वं पदं तत्त्वमसि ह्यतः। भूरप्स्वग्नौ तास्सवायौ सखे तत्प्रविलापयेत्। द्रव्ये तमसि तत्सत्त्वे रजस्सत्त्वं तमस्यथ। अहङ्कृतौ तन्महति साविद्यायां लयोद्वयोः साध्यायां सा ब्रह्मणीत्थं त्वं पदं व्यतिरेकतः। व्याख्यारूपैकसद्वस्तु सृष्टेः प्राक् चाधुनापि तत् त्वं श्रोत्रात्मेन्द्रियातीतमस्यैक्यमनुभूयताम्। सृष्टेः प्राक् सच्चिदानन्दरूपोऽद्याहङ्कृतिर्लयात्। प्राग्वदूर्ध्वमपि दृक्त्वं या सृष्ट्यस्तित्वकल्पना। गवाधाराहङ्कृतेः प्राक् स्थानाभावान्न साध्य चेत् तद्वत् क्वास्तित्वमेकोतो द्वितीयो ब्रह्मचिन्मयः। ब्रह्मबुद्ध्याद्वयाभावाद्देह्यहङ्कृतिसंशयात् शिष्यतेऽत्र निराकारः क्वाख्यारूपात्मकं जगत्। स्रग्भोगिवद्दृष्टमपि ज्ञानदीपान्न ते भ्रमः। ज्ञानं त्यक्त्वा दृढाभ्यासी भ्रमेणापि न युज्यते। स्रज्यह्यभावः प्रागूर्ध्वं तद्वद्ब्रह्मणि चास्यतु। अभावाच्छून्यतां मैः तज्ज्ञसच्चित्सुखात्मक। भास्वान्नित्यः प्रबोधोऽयं वेदा भ्रान्तहितैषिणः। साधकान्यद्वा कार्याणि साध्याभावान्न कुर्वतः। भगवद्वाक्यतोऽसक्तः कुरुवातैर्न लिप्यसे। मनो विनापि ज्ञातासि ध्यानादेः किं प्रयोजनम्। अदेहप्राणहृद्धर्मः प्रारब्धाशीः सुखं वस। इदं रहस्यं बोधाख्यं
तज्ज्ञो ब्रह्ममयो भवेत्। अदेह प्राण हृद्धर्मः प्रारब्धाशीः सुखं वस। इदं रहस्यं बोधाख्यं तज्ज्ञो ब्रह्ममयो भवेत्। इति बोधाख्यं द्वितीयं रहस्यम्। इति श्री परमहंस परिव्राजकाचार्यवर्य श्रीवासुदेवानंद सरस्वती स्वामी महाराजैः विरचितः श्रीद्विसाहस्री श्री गुरुचरित्रं संपूर्णम्। मंगलं गुरुवर्याय दत्तात्रेयाय मंगलं श्रीपादश्रीवल्लभाय सदा भवतु मंगलं। भक्ताभीष्टप्रदायास्तु सर्वानिष्टहराय च नरसिंहयतीशाय मंगलं शुभमंगलं मंगलं शुभमंगलं। अवधूतचिंतन श्री गुरुदेव दत्ता।